देहाय दक्षिणामूर्तये नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयताम् तेनेशस्य विधीयतामपचितिः काम्येमतिस्त्यज्यताम् पापौघः परिधूयतां भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छाव्यवसीयतां निजगृहात् पूर्णं विनिर्गम्यताम् आत्मेच्छाव्यवसीयतां निजगृहात् पूर्णं विनिर्गम्यताम्। वयम् आरंभतः दृष्टवन्तः भगवत्पादाचार्याः भगवान् शंकराचार्याः अस्मान् उपदिशन्तः सन्ति। अस्माभिः सदा सर्वदा अध्ययनस्य एकं शीलम् आनेतव्यम्। अध्ययनस्य एकम् आचरणम् अस्माकं जीवने सदा सर्वदा भवतु। किम् अध्येतव्यं? तदा वेदाः अध्येतव्याः। वेदाः अध्येतव्याः इति यदा उच्यते तदा स्मृतयः अपि तदन्तर्भूताः अस्माभिः गणनीयाः। यतः श्रुतिः इति वेदः श्रुतिम् अनुसरति स्मृतिः। अतः स्मृतिरपि वेदानामेव एकः भागः इति वक्तुं यद्यपि एवं वक्तुं नास्ति, भागः न, परन्तु वेदेषु ये विचाराः निर्दिष्टाः सन्ति ते एव विचाराः स्मृतिषु अपि सन्ति। अतः स्मृतीनाम् अध्ययनं। पुनः स्मृतिम् अनुसरन्ति यदि अन्ये ग्रन्थाः तर्हि ते ग्रन्थाः अपि अत्र सर्वे स्वीकार्याः भवन्ति। अतः महतां पूज्यानाम् आचार्याणां साधूनां सन्यासिनां विदुषां यदि प्रवचनानि सन्ति अथवा ग्रन्थाः सन्ति, यानि प्रवचनानि ये ग्रन्थाः स्मृतिं वेदान् अनुसरन्ति ते अपि अस्माभिः अध्ययने स्वीकरणीयाः आनेतव्याः। अतः एवम् अस्माकं जीवने सदा सर्वदा अध्ययनस्य अभ्यासस्य एकः स्वभावः यथा भवेत् तथा प्रयासः करणीयः। इदानीं तत्र पठित्वा ज्ञात्वा यत् किमपि अस्ति यत् ज्ञातं तस्य जीवने आचरणं करणीयम्। अतः यदा आचरणं कुर्मः तदा एव तस्य पठितस्य अंशस्य उपयोगः अस्ति। इदानीं वर्तमानकाले शिक्षणस्य किञ्चित् वैचित्र्यम् अस्ति। अस्माकं बालाः यत् पठन्ति तेषां जीवने तस्य उपयोगः एव नास्ति। वस्तुतः यत् पठामः तस्य उपयोगः आवश्यकः भवति, तदेव अध्ययनमस्ति।
अतः वयं यत्किमपि पठितवन्तः ज्ञातवन्तः तस्य अस्माकं जीवने आचरणं भवेत्। तदर्थम् अग्रिमसोपानमस्ति, अग्रिमसाधना। पुनः यदा वयं व्यवहरामः तदा अस्माकं व्यवहारः आचरणम् अपि कीदृशं भवेत् तदपि विचारः अपेक्षते। अर्थात् तद् आचरणं तानि कर्माणि अस्माकं ईश्वरस्य पूजा भवेत्। अतः कर्म एव पूजा इति उच्यते। तानि कर्माणि अस्माकं ईश्वरस्य पूजारूपाणि भवन्तु। इत्युक्ते कर्मयोग भावनया ईश्वरार्पण बुद्ध्या कर्माणि भवन्तु। तथा भवन्ति चेत् कर्माणि अस्माकं बन्धनानि शिथिलानि कुर्वन्ति। अन्यथा तानि एव कर्माणि अस्मान् दृढतया बध्नन्ति। अतः कर्मयोगदृष्ट्या कार्यं कर्तुं तृतीयं साधनं सूचयति भगवत्पादाचार्यः। अनन्तरम् इदानीं यदा एतावन्ति कर्माणि सन्ति, जीवने बहूनि कर्माणि सन्ति, अतः तत्र अस्माभिः तेषां किञ्चित् सॉर्ट आउट आवश्यकं भवति। सर्वाणि कार्याणि सर्वाणि कर्माणि जीवने आवश्यकानि न भवन्ति। अतः तत्र किञ्चित् विचारः अपेक्षते। तदर्थं विचारस्य इतोपि शनैः सूक्ष्मता अग्रिम यानि साधनानि सन्ति तेषु वयं प्रतिसाधनं विचारस्य सूक्ष्मताम् अवलोकयितुं शक्नुमः। आरम्भे ज्ञानं ज्ञात्वा विचारः, परन्तु सः विचारः स्थूलविचारः स्थूलकर्मणां विषये। अनन्तरं जीवने तेषां क्रियान्वयनं तदपि विचारेण, परन्तु सः विचारः किञ्चित् सूक्ष्मतां प्राप्नोति। ततः परम् इदानीं बहूनि कर्माणि सन्ति, सर्वेषां विषये किञ्चित् विचारः करणीयः। अतः इतोपि सूक्ष्मतया विचारस्य आरम्भः भवति। अतः कीदृशानि कर्माणि सन्ति, केषां कर्मणां जीवने आवश्यकता अस्ति, केषां कर्मणां जीवने आवश्यकता नास्ति। अतः अनावश्यकानि यानि कर्माणि सन्ति तानि अस्माभिः निष्कासनीयानि, तद्विषये चिन्तनमपि अस्माभिः त्यक्तव्यम्। अतः तदर्थं किम् इति अग्रे विचारः आरभ्यते। सः विचारः अस्ति काम्ये मतिस्त्यज्यताम्। अत्र काम्य शब्दः अस्ति, कमुदीप्तौ धातुः अस्ति। बहवः अर्थाः भवन्ति, प्रकाशने द्योतने इति विशेषः अर्थः। तथैव अत्र ये पदार्थाः सन्ति ते पदार्थाः स्वगुणधर्म द्वारा जनान् आकर्षयन्ति। अर्थात् तेषु पदार्थेषु यत् चाकचिक्यमस्ति, सौन्दर्यमस्ति, तत् सौन्दर्यम् आकर्षते। सोऽपि अर्थः एतस्य धातोः एव अस्ति। उदाहरणं यथा पुष्पमस्ति, पुष्पस्य सौन्दर्यम् आकर्षणं जनयति। यदा आकर्षणं जनयति पुष्पं प्राप्तुम् इच्छा भवति। अतः सा या इच्छा अस्ति सः अर्थः, अर्थात् आकर्षणेन पदार्थस्य प्राप्तये मनसि उत्पद्यमाना इच्छा, सः अर्थः अपि एतस्य धातोः अस्ति। अतः कामना इति उच्यते। तस्मादेव अत्र ण्यत् प्रत्ययद्वारा कृदन्त प्रकरणे ण्यत् प्रत्ययेन काम्यम् अथवा काम्य इति शब्दस्य निर्मितिः भवति। तत् काम्य अर्थः अस्ति यत् अस्माकं कृते योग्यम् इति प्रतीयते
तद्विषय या कामना काम्यम कामितुम कामयितुम वा योग्यम अर्थात तस्मिन् पदार्थे सा योग्यता अस्माकं कृते दृश्यते येन तत् पदार्थं वयम् इच्छामः अतः तदस्ति काम्यम्। अत्र वस्तुद्वयम् अस्ति, एकः पदार्थः अस्ति, पदार्थस्य गुणधर्माः सौन्दर्यम् आकर्षकत्वं, द्वितीयम् अस्माकं इच्छा प्राप्तुम् इच्छा। एवं काम्ये एतस्मिन् विषये वयम् अग्रे कालक्रमेण इतोपि चिन्तयामः काम्य शब्दस्य विषये। परन्तु काम्यम् इत्युक्ते अस्माकं कामनाः इति सामान्यः अर्थः। याः कामनाः सन्ति ताः कामनाः अर्थात् काम्यते इति यं विषयं वयम् इच्छामः सः विषयः एव काम्यं भवति। अर्थात् विषयेषु अस्माकम् इच्छा या अस्ति सा इच्छा त्यक्तव्या। तत् प्राप्तुं बुद्धिः अस्माकं या बुद्धिः अस्ति सा बुद्धिः त्यक्तव्या। अतः मतिः त्यज्यताम्, काम्ये मतिः त्यज्यताम्। बहूनि कर्माणि सन्ति, पश्यतु नित्यनैमित्तिककर्माणि सन्ति। अग्रे उक्तम् नित्यकर्माणि, नैमित्तिककर्माणि, प्रायश्चित्तकर्माणि। एवं जीवने तादृशानि यानि कर्माणि सन्ति येषां कर्मणां तादृशं बन्धनं नास्ति, अपि तु भिन्नरूपेण तस्य कार्यं तेषां कार्यमस्ति। अस्माकं कानिचन कर्माणि एतानि तथा सन्ति वयं ज्ञात्वा अज्ञात्वा कुर्मः एव। उदाहरणं वयं भोजनं कुर्मः, भोजनार्थं पाकस्य निर्माणं कुर्मः। पाकनिर्माणसमये शाककर्तनं, प्रक्षालनं, पात्रक्षालनं अथवा चुल्यां पाककर्माणि, तत्र केचन सूक्ष्माः जीवाः भवन्ति यान् जीवान् वयं नेत्राभ्यां द्रष्टुं न शक्नुमः, तेषां नाशनमस्ति। तादृश पापकर्माणि अपि भवन्ति। गमनागमनसमये केचन जीवाः अस्माकं वाहनस्य चक्रेषु आगच्छन्ति अथवा पादयोर्मध्ये आगच्छन्ति। कदाचित् श्वासस्वीकरणसमये अपि अत्यन्त सूक्ष्मजीवाः उदरं प्रविशन्ति। एवं चिन्तयामश्चेत् बहूनि तादृशानि कार्याणि सन्ति यत्र अनवधानेन अथवा ज्ञानेन कदाचित् अनन्यगतिकया कोऽपि मार्गः नास्ति। यदि गृहे बहु मशकाः सन्ति, मशकान् निवारयितुं किञ्चन उपायः करणीयः भवति, कश्चन उपायः करणीयः भवति, किञ्चन उपायं कुर्मः, तत्रापि हानिः अस्ति। कदाचित् जीवाः मरणं नापि प्राप्नुवन्ति, परन्तु श्वासोच्छ्वास स्वीकरणस्य कष्टं भवति, तदपि हिंसा एव अस्ति। हिंसादिविषयाः अग्रे आगच्छन्ति। अतः एतादृशं यत्किमपि पापकर्म अस्ति तदुच्यते दुरितं। नित्यकर्मद्वारा दुरितक्षयं भवति, अर्थात् तादृश पापकर्मणां पापानां क्षयं भवति। अतः नित्यकर्माणि जीवने आवश्यकानि, तानि भवन्तु, तेषां त्यागः न आवश्यकः। तथैव कानिचन तथा कर्माणि सन्ति यानि कुर्मश्चेत् अन्येषां सर्वेषां कृते सन्तोषकरं भवति। कश्चन बुभुक्षितः भोजनम् अपेक्षते, किञ्चित् भोजनं दद्मः, तस्य क्षुधा तृप्तिः भवति, तस्य अंतरात्मा प्रसन्नः भवति। अंतरात्मा यदा प्रसन्नः भवति, बॉडी लैंग्वेज द्वारा मुखे प्रसन्नतायाः अनुभूति अस्माभिः दृश्यते। अनन्तरं तस्य संतृप्तिं दृष्ट्वा अस्माकं मनः अपि प्रसन्नं भवति। तादृश कार्याणि
केवलं तस्य संतृप्त्यर्थं न सन्ति, अस्माकमपि आनन्दाय भवन्ति। तानि कार्याणि भवन्तु जीवने, सम्यक् अस्ति, आवश्यकमस्ति। तानि कार्याणि सन्ति चेत् अस्माकं जीवने अस्माकं मनः सदा सर्वदा निर्मलतां प्राप्नोति, स्वच्छं भवति, बुद्धिः स्वच्छा भवति। स्वच्छा बुद्धिः एव आध्यात्मिक कार्ये आगच्छति। मलिना बुद्धिः कदापि ईश्वरस्य दर्शनं कारयितुं समर्था नास्ति। स्वच्छा बुद्धिः एव ईश्वर दर्शनं कारयितुं समर्था भवति। अतः तादृशानि कार्याणि अपि भवन्तु, तानि आवश्यकानि। परन्तु इतोपि बहूनि कार्याणि तथा सन्ति येषां विषये किञ्चित् चिन्तनं करणीयं। कीदृशानि कार्याणि भवितुम् अर्हन्ति वयं किञ्चित् पश्यामः। भवतां स्क्रीन् मध्ये अहं दर्शयामि। एतानि यानि कर्माणि सन्ति, अर्थात जीवने अस्माकं मनसि एवं भवति, एतद् आवश्यकमस्ति, तद् आवश्यकमस्ति, तद् अस्माकं समीपे भवतु, एतद् अस्माकं समीपे अस्ति चेत् सौकर्यम्, एतद् अस्ति चेत् मम आनन्दः, नास्ति चेत् मम दुःखं। यथा कश्चन बालः क्रीडनकं प्राप्तुं प्रयत्नं करोति, क्रीडनकं नास्ति चेत् रोदनं करोति, तथैव अस्माकं मनः अपि अस्ति। जगति बहवः पदार्थाः सन्ति, तत्सर्वं प्राप्तुं प्रयत्नं करोति, न प्राप्यते चेत् दुःखम् अनुभवति। सर्वेषां पुरतः रोदनं कर्तुं तु न शक्नोति, परं दुःखम् अनुभवति। एवं कथं भवति? अतः तस्य मूलमस्ति अस्माकं मनसि काचित् अपूर्णता अनुभूयते। मम समीपे एतद् नास्ति इति एव अपूर्णता अस्ति। अतः अपूर्णतां पूरयितुं यदा एषा कामना भवति, अपूर्णतायाः अनुभूतिः भवति मनसि, हृदये, बुद्धौ, तदा तत् प्राप्तुं प्रयत्नः भवति। अनन्तरं तानि सर्वाणि अपि आनयामः। बालकस्य हस्ते 15 क्रीडनकानि सन्ति, एकं क्रीडनकं नास्ति चेत् किम्? परन्तु तद् आवश्यकमेव। तथैव अस्माकं हस्ते शतशः वस्तूनि सन्ति, 100 वस्तूनि सन्ति, तथापि 101 इति वस्तु प्राप्तुं वयम् इच्छामः, प्रयासं कुर्मः। वस्तुतः किम् अस्ति? वयं यदि चिन्तयामः अस्माकं जीवने, एतस्य अस्माकं जीवने किं रोल् अस्ति, अर्थात् एतस्य उपयोगिता कियती अस्ति। यदि एतद् वस्तु जीवने नास्ति तर्हि किं जीवितुं न शक्नुमः वा? यथा प्राणवायुः अस्ति, प्राणवायुः नास्ति चेत् जीवितुं न शक्यते। अतः प्राणवायुः आवश्यकः। तद्वत् एतद् यत् ऐटम् अस्ति, वस्तु अस्ति, एतद् जीवने नास्ति चेत् किं जीवितुं न शक्नुमः? तस्मिन् विषये 10 वारं विचारं कुर्मः चेत् ज्ञायते तथा नास्ति, जीवितुं शक्यते। अतः अर्थः कः अस्ति? जीवितुं शक्यते, तथापि तद् मम समीपे भवतु। एवं कदाचित् तेन किं साधयामः, किम् आवश्यकमस्ति, आवश्यकता कियती अस्ति, कियता प्रमाणेन अस्ति, नास्ति चेत् अपि शक्यते वा न शक्यते इति विचारं कुर्मः चेत् तेषां वस्तूनाम् उपयोगिता न्यूना भवति। परन्तु यदा वयं न एतत्तु मम समीपे नास्ति, भवेत्, आवश्यकमस्ति, अतः
किमुच्यते कामनया एव काचित् अपूर्णता यदा जीवने दृश्यते तदा पूर्त्यर्थं मनसि काचित् कामना भवति अनन्तरं तदर्थं वयं प्रयासं कृत्वा जीवने तादृशपदार्थानां सङ्ग्रहं कुर्मः। अस्माकं गुजराती भाषायाम् उच्यते जनानां स्थितिः किम् अस्ति संग्रहेलो साप पण कामनो एवं चिन्तयति। गृहेषु स्टोर मध्ये पश्यामः चेत् तादृशानि वस्तूनि भवन्ति येषां जीवने कदापि उपयोगः न अभवत् तथापि सर्वं पूरितमस्ति। अतः उच्यते संग्रहीतः सर्पः अपि कश्चन मृतसर्पः मार्गे लब्धः अनन्तरं दण्डे स्वीकृत्य आनीय गृहे स्थापयामः। किमर्थं? कदाचित् कार्याय भविष्यति। किमपि वस्तु अस्ति चेत् आनीय स्थापयामः, कदाचित् कार्याय भविष्यति। अतः अहं दूषणं न करोमि। यदा मार्केट् गच्छामः, वयम् आपणं गच्छामः, अनन्तरं वस्तुद्वयं स्वीकर्तुं गच्छामः, 25 वस्तूनि स्वीकृत्य आगच्छामः। कदाचित् आवश्यकता भविष्यति, एतत् भवतु, कदाचित् आवश्यकता भविष्यति। एवम् अस्माकं स्थितिः अस्ति। अतः इति एकम्, अर्थात् कदाचित् आवश्यकता भवेत् इति एकं चिन्तनं। द्वितीयं किमस्ति? इतोपि किञ्चित् आवश्यकम्, अर्थात् सन्तुष्टिः नास्ति। इतोपि किञ्चित् आवश्यकम्, इतोपि किञ्चित् आवश्यकम्, तत्र प्रयासः भवति। कदाचित् एव जीवने उपयोगः अस्ति नास्ति तद् न दृश्यते। अस्तु, विना मूल्यम् अस्ति खलु, स्वीकरोतु, धनं दातव्यं नास्ति। अतः एकं क्रीणीमः, तेन सह वस्तुद्वयं विना मूल्यम् उपलभ्यते। तस्य वस्तुद्वयस्य कार्यम् अस्ति वा नास्ति इति वयं न जानीमः, परन्तु अस्ति, विना मूल्यम् उपलभ्यते, स्वीकुर्मः। अतः एवमपि भावनाः भवन्ति, कदाचित् विचारं न कुर्मः। एवं मम समीपे भवेत्, मम आवश्यकता अस्ति, एतदस्ति चेत् सम्यक्, जनाः पश्यन्ति मम समीपे बहूनि वस्तूनि सन्ति, उपयोगः अस्ति नास्ति, एवम् अनन्तरम् अपूर्णतायाः भावना, तस्मात् कारणात् एषा स्थितिः भवति। पश्यतु, बहु उत्तमम् एकं सुभाषितमस्ति। निःश्वो वेष्टिशतं शती दशशतं लक्षं सहस्राधिपः लक्षेशः क्षितिपालतां क्षितिपतिश्चक्रेशतां वाञ्छति चक्रेशः पुनरिन्द्रतां सुरपतिः ब्राह्मं पदं वाञ्छते ब्रह्मा शैव पदं शिवो हरिपदं चाशावधिंको गतः। बहुत सुभाषितमस्ति। निःश्वः अर्थात यस्य समीपे 1 रूप्यकम् अस्ति अथवा किमपि नास्ति, सः किमिच्छति? किञ्चित् 10 रूप्यकाणि प्राप्यन्ते चेत् सम्यक् इति चिन्तयति। निःश्वः वेष्टिशतं, यस्य समीपे 1 नाणकम् अस्ति सः 100 नाणकम् इच्छति। यस्य समीपे 100 अस्ति सः 10 इच्छति, 1000 इच्छति। यस्य समीपे 1000 अस्ति सः 1,00,000 इच्छति। यः लक्षाधिपति अस्ति सः कोट्यधिपति भवितुम् इच्छति। 10,000 कोटि, 1 कोटि, लक्षे सः, अर्थात यः लक्षाधिपति अस्ति, कोट्यधिपति अस्ति, सः किं चिन्तयति? एकं साम्राज्यं भवतु मम समीपे। कदाचित् राजा अपि भवितुम् इच्छति, क्षितिपालताम् इच्छति। क्षितिपालः राजा किम् इच्छति? चक्रेशताम्, अहं चक्रवर्ती राजा भवेयम् इति इच्छति। चक्रवर्ती राजा किम् इच्छति? अहम् इन्द्रः भवामि इति चिन्तयति, स्वर्गस्य अधिपतिः अथवा त्रिलोकाधिपति भवामि इति चिन्तयति। यः इन्द्रः त्रिलोकाधिपति अस्ति सः किम् इच्छति? अहं ब्रह्मपदम्, अर्थात जनाः यथा ब्रह्मदेवस्य पूजां कुर्वन्ति मम कुर्वन्तु इति इच्छति। अस्तु, ब्रह्मा अपि किमपि इच्छति। ब्रह्मा किम् इच्छति? शैवपदं, शिवस्य पदं, शिवः विष्णोः पदम्। आशावधिं कः गतः?
आशायाः सीमा केनापि न प्राप्ता, अर्थात आशा कदापि समाप्ता न भवति, अतः उच्यते आशा अमरा। आशा अमर है, अर्थात आशा कदापि मरणं मृत्युं समाप्तिं न प्राप्नोति, सर्वदा तिष्ठति। एवं एषा स्थितिः। वयं यदा आत्मज्ञानम् इच्छामः, अस्माकं विषयः संसारस्य सुखवैभवमिति नास्ति, आत्मज्ञानमिति अस्ति, तदा तद्विषये यदा विचारं कुर्मः तदा एतेषां पदार्थानां जीवने कापि उपयोगिता एव नास्ति। एवं विचारः करणीयः भवति। पश्यतु, सुखं किं पदार्थेषु भवति, विषयेषु भवति इति एकवारं चिन्तयामः। सुखम यदि पदार्थेषु भवति तर्हि सर्वदा तिष्ठति। यदि सुखम पदार्थस्य स्वभावः अस्ति तर्हि सर्वदा भवेत्। यथा विषम, विषस्य स्वभावः कः वयं जानीमः। यदि मरीचिका यदि कटु न भवति तर्हि मरीचिका न उच्यते, तदा भिण्डीनकं वदामः, न तु मरीचिका। आम्रफलं यदि मधुरं नास्ति तर्हि आम्रं नास्ति। अतः यः स्वस्य स्वभावं सर्वदा एवमेव स्थापयति सः पदार्थः एव वस्तुतः सः गुणः तस्मिन् अस्ति इति उच्यते, अन्यथा नास्ति। यदि सुखं पदार्थेषु अस्ति तर्हि सर्वदा भवेत्। उदाहरणं यथा यत्र शैत्यम् अस्ति शीतकाले तदा स्वेदकं सुखं ददाति। यदा शीतकालः गतः तदा तदेव स्वेदकं सुखं न ददाति, दुःखं ददाति, कष्टं ददाति, धर्तुं न शक्यते। यदि स्वेदके सुखम् अस्ति तर्हि सर्वदा भवेत्। अर्थात सुखम स्वेदके नास्ति, सुखम केवलं शीतरक्षणेन अस्ति। शीतरक्षणं भवति, तस्मात् अस्माभिः सुखस्य काचित् अनुभूतिः प्राप्यते। अर्थात अस्माकं मानसिकी अवस्था अस्ति। इदानीम् एवम् अभवत्, एतेन तस्मात् सुखं प्राप्तम्। अतः सुखम् इति पदार्थेषु न विद्यते, विषयेषु न विद्यते। यदि मिष्टान्नं सुखं ददाति तर्हि सर्वेभ्यः दद्यात्। येषां सुगर् अस्ति तेषां कृते मिष्टान्नं किं सुखं दास्यति? यदि मिष्टान्नं सुखमस्ति तर्हि तस्य कृतेपि सुखरूपं भवेत्? नास्ति। अतः सुखरूपता यदस्ति तद् पदार्थेषु नास्ति। सुखरूपता अस्माकं स्वभावः अस्ति, आत्मनः स्वभावः। वयं यदा किमपि वस्तु इच्छामः तदा अस्माकम् इच्छा प्रबला भवति। यदा इच्छा प्रबला भवति तदानीम् अस्माकं मनसि तस्मिन् विषये सदा सर्वदा विचारः प्रचलति। यदा सदा सर्वदा विचारः प्रचलति तदा मनः स्वस्थं न भवति, शान्तिं न अनुभवति। अनन्तरं यदा यस्मिन् विषये विचारः प्रचलति तद यदि प्राप्यते तदा तत् प्राप्य एव मनः वस्तु प्राप्य विचारं स्थगयति। यदा विचारं स्थगयति तदानीं शान्तिः अनुभूयते। शान्तिः एव सुखं। तदानीं वयं किं चिन्तयामः? एतद् एकं वस्तु मम अपेक्षितमासीत्, एतद् वस्तु प्राप्तम्, अतः मनः इदानीं सुखम् अनुभवति, अतः सुखम् एतस्मिन् अस्ति। वस्तुतः तस्मिन् वस्तुनि सुखं नास्ति।
वस्तुनि सुखं भवति चेत् सर्वदा तिष्ठति, सर्वदा तु नास्ति। कदाचित् तदेव वस्तु यदा एकवारं नष्टं भवति अथवा कोऽपि चोरयति अथवा पुरातनं जातं तदा सुखं तत्र न अनुभूयते। सुखम् अस्ति चेत् सर्वदा सुखं भवेत्। अतः यदा वयं विचारं कुर्मः तदा ज्ञायते वस्तुतः अस्माकं मनः तस्मिन् विचारे व्याप्तः इति कारणात् अस्माकं अंतरात्मनः या शान्तिः अस्ति सा शान्तिः कुत्रचित् अधः गता। अनन्तरं केवलं विचारस्य प्राबल्यं। यदा वस्तुनः प्राप्तिः अभवत् ते विचाराः सडन्ली डौन् अभवन्, गताः अधः। यदा विचारः समाप्तः, यथा समुद्रे तरंगः समाप्तः तदा समुद्रस्य शान्तस्वरूपं पश्यामः। वस्तुतः समुद्रः तु शान्तः एव अस्ति। वायोः कारणात् तरंगाः दृश्यन्ते, तस्मात् वयं किम् अनुभवामः? इदानीं समुद्रः अशान्तः, समुद्रस्य अन्तः प्रविशति चेत् तरंगाः न सन्ति, तत् तु शान्तिः अस्ति। तद्वत् अस्माकम् अन्तः शान्तिः अस्ति, परन्तु बहिः मनसः चाञ्चल्यं विषयानां कृते पदार्थानां कृते भवति। तस्मात् अस्माकं शान्तिः कुत्रचित् गता भवति, स्थिता भवति। बहिः शान्तेः अनुभूतिः न भवति, परन्तु तेव विचाराः यदा गच्छन्ति, यथा गगने मेघाः सन्ति अतः सर्वत्र वातावरणं परिवर्तितम्, एकवारं मेघाः समाप्ताः चेत् सर्वं स्वच्छं। तथैव अस्माकं सुखम् अस्माकम् अन्तः अस्माकं स्वरूपे अस्ति। अतः तदेव स्वरूपं यदा अन्य सर्वेभ्यः विचारेभ्यः यत् आच्छन्नमासीत् तदेव स्वरूपम् इदानीं प्रकटितम्। इत्युक्ते आवरणं गतं, स्वरूपं तु तत्रैव अस्ति, आवरणं गतं, पुनः सुखस्य शान्तेः अनुभूतिः भवति। यतः अनुभूतिः मनसा बुद्ध्या भवति। अतः मनः अनुभूतिं कर्तुम् इदानीं स्थित्यां नास्ति, अतः नानुभवति। उदाहरणं यथा बहु प्रत्यक्षं वदामि। कश्चन मनुष्यः अस्माकं गृहे अपि चिन्तयतु, अथवा वयमपि कदाचित् बहु क्रोधः भवति। इदानीं क्रोधसमये यावदपि सुन्दरं पयोहिमं ददातु, तस्मिन् पयोहिमे रुचिः न भविष्यति, आनन्दः न भवेत्। कदाचित् कोऽपि बलात् भोजयति चेदपि तस्य सुखस्य अनुभूतिः न भविष्यति। कारणं किं? कारणं क्रोधः तस्मिन् समये पूर्णरूपेण व्याप्तः आसीत्। अतः यदा क्रोधः अस्ति, मनः शान्तं नास्ति, तदा येन मनसा वयं सुखस्य अनुभूतिं कुर्मः, दुःखस्य अनुभूतिं कुर्मः, तत् मनः यदि दुःखे एव व्याप्तमस्ति, विचारे एव व्याप्तमस्ति, तदा सुखस्य प्रवेशस्य कृते मार्गः एव नास्ति। कुतः सुखस्य अनुभूतिः भवेत्? अतः साधनं तु मनः अस्ति। यदि मनः एव उद्विग्नम् अस्ति तर्हि अस्माकं समीपे विद्यमानस्य सुखस्य प्रयोजनं तत्र न दृश्यते इति एकं स्पष्टं। विषयेषु सुखमस्ति इति भ्रमः। स्पष्टमेतत्, विषयेषु सुखमस्ति इति भ्रमः। अतः पश्यतु, अन्यः एकः विचारः। बृहदारण्यक उपनिषदि याज्ञवल्क्यः ऋषिः तत्र सः विद्याभ्यासं करोति, वेदाध्ययनं करोति, गृहस्थाश्रमं प्रविशति, गुरुकुलं चालयति, सर्वान् अध्यापयति। अर्थात् क्रमशः तस्य ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः
एवं आश्रमत्रयं सः अनुभूय अनन्तरं चतुर्थे आश्रमे सः सर्वमपि त्यक्त्वा सन्न्यस्तम् आश्रमं प्रति सन्न्यासाश्रमं प्रति सः प्रविशति। यदा प्रविशति तदा सः तस्य पत्नीद्वयम् आह्वयति। ज्येष्ठा पत्नी अस्ति मैत्री। सः वदति मम एषा या सम्पत्तिः अस्ति, इदानीं सम्पत्तेः विभागं कृत्वा एकः भागः भवत्यै एकः भागः तस्यै। तदा मैत्री पृच्छति तथा किमस्ति यत् भवान् एतत् सर्वं सुखं सम्पत्तिं त्यक्त्वा अग्रे गच्छन् अस्ति। तदा सः वदति यत् एतत् सर्वं यत् बाह्यं साधनं सुखम् अस्ति, एतत् तु आत्मनः सुखं नास्ति। अतः परम सुखं परमपुरुषार्थः एव परमसुखम् अस्ति। तदर्थं सन्न्यस्ताश्रमः अस्ति। इदानीम् अहं तस्मिन् आश्रमे प्रविशामि। इदानीम् अहं केवलम् एकान्तेन स्थित्वा चिन्तनं करिष्यामि। अहं परमात्मना या स्थितिः अस्ति तस्यां स्थितौ स्थास्यामि इति वदति। तदानीं मैत्री पृच्छति यदि तदेव परम सुखम् अस्ति तर्हि एतत् मह्यं किमर्थं ददाति? मम एतस्य का आवश्यकता? येनाहं सुखी न स्याम् तेन अहं किं कुर्याम्? येन मम सुखं पूर्ण सुखं येन न प्राप्यते तत् स्वीकृत्य अहं किं करिष्यामि? तदानीं सः उपदिशति आत्मनस्तु कामाय सर्वं। तत् सा पृच्छति किञ्चित् उपदिशतु। एतस्मिन् विषये यदा अग्रे विषयः आगमिष्यति तदा चर्चयामः। आत्मनस्तु कामाय सर्वं सुखं भवति, सर्वं प्रियं भवति, न तु पत्युः कामाय। अर्थात् अत्र तात्पर्यं किमस्ति? अस्माकं सर्वेषामपि व्यवहारः स्वसुखं यदस्ति तस्य उपरि एव भवति, तत्र डिपेंड अस्ति। यदि कस्यचित् व्यवहारेण दुःखं भवति तर्हि वयं तं जनं त्यक्तुम् इच्छामः। यदि तस्य व्यवहारेण सुखं भवति तदा सः अस्माकं समीपे भवतु, अन्यथा मास्तु। अतः सुखमपि दुःखमपि यत् स्वीकरणीयं यत् त्याज्यं द्वयोः मध्ये रागः द्वेषः इति उत्पद्यते। यत्र रागः भवति तत् प्राप्तुम् इच्छा भवति, यत्र द्वेषः भवति तत्र त्यक्तुम् इच्छा भवति। अर्थात् अर्थः एषः अस्ति यत् प्रत्येकमपि मनुष्यः स्वस्य सुखाय एव व्यवहरति, परन्तु सुखप्राप्त्यर्थं तस्य यत् क्षेत्रमस्ति तत् क्षेत्रं योग्यं नास्ति। सः जगतः पदार्थेषु सुखस्य अन्वेषणं करोति, अर्थात् रांग साइड अस्ति, भिन्न दिशि कार्यं करोति। यस्यां दिशि प्रयत्नः करणीयः भवति तत्र न करोति, अन्यत्र करोति। अतः तत्र विचारस्य आवश्यकता भवति। एकम् अन्यः एकः अंशः अस्ति, बहु सूक्ष्म अंशः अस्ति। अस्माकं शरीरे पंचकोशाः सन्ति। वयं जानीमः अन्नमयः कोशः, प्राणमयः कोशः, मनोमयः कोशः, विज्ञानमयः कोशः, आनन्दमयः कोशः। इदानीम् एकः अपि कोशः यदि डिस्टर्ब भवति, विक्षेपं प्राप्नोति, तर्हि तस्य प्रभावः अन्य कोशेषु भवति। यदि शिरोवेदना अस्ति, अर्थात् अन्नमय कोशः स्थूल शरीरं किंचित कष्टं यदा अनुभवति, तदा अन्नमय कोशः यदा विक्षेपं प्राप्नोति तदा प्राणानामपि व्यस्तता, अर्थात्
कदाचित् प्राणाः अधिकाः भवन्ति, न्यूनाः भवन्ति। प्राणानां कारणात् कदाचित् ब्लड प्रेशर वर्धते, यथा प्रेशर वर्धनमपि तस्मादेव भवति। अतः शरीरस्य प्राणमयकोशः अपि विक्षेपं प्राप्नोति। इदानीं यदा प्राणमयकोशः विक्षेपं प्राप्नोति तदा मनः अपि सुखं त्यजति, अतः मनोमयकोशः अपि विक्षेपं प्राप्नोति। यदा मनोमयकोशः विक्षेपं प्राप्नोति तदा उपदेशः कार्याय न भवति। किमपि उत्तमं विचारं वदतु स्वीकर्तुं नास्त्येव। अतः विज्ञानमयकोशः अपि गतः। विज्ञानमयकोशः गतः तदा योग्यम् अयोग्यं किमपि स्वीकर्तुं विचारं कर्तुं सामर्थ्यं गतं चेत् आनन्दः कुत्र तिष्ठति? मनः तु विक्षेपे अस्ति। एतत्तु वयं क्रमशः दृष्टवन्तः, परन्तु मध्ये अपि भवति। यदा प्राणमयः कोशः यदि एकवारं विक्षेपं प्राप्नोति तर्हि अधः अन्नमयकोशः अपि उपरि मनोमयकोशः अपि। अत्र वयं पदार्थेषु विषयस्य अन्वेषणं, विषयेषु सुखस्य अन्वेषणं कर्तुं विचारं कुर्मः। सततं वयं तदर्थमेव जीवने न जाने किं किं कुर्मः। अतः मनः यदा विक्षिप्तमस्ति तदा मनसः विक्षेपकारणात् अतः प्राणमयकोशः अपि विक्षेपं प्राप्नोति। अतः जनानां ब्लड प्रेशर समस्या इत्यादि समस्याः बहवः समस्याः भवन्ति। कदाचित् तस्मात् कारणात् अपि बहवः रोगाः अपि भवन्ति। मनः एकवारं विक्षिप्तमस्ति, अतः रोगाणां प्रवेशद्वाराणि उद्घाटितानि। प्राणमयकोशः विक्षिप्तः, तस्मात् तस्य शरीरं, तस्य प्रभावः स्थूलशरीरे भवति। स्थूलमयशरीरस्य कोशाः अपि स्थूलमयशरीरमपि विक्षेपं प्राप्नोति, रोगाः प्रविशन्ति, भिन्नभिन्नरोगाः भवन्ति। तथैव विज्ञानमयकोशः, अन्ये कोशाः अपि तस्मात् प्रभाविताः भवन्ति। अतः अत्र विचारः, विवेकः इत्युक्ते कः? के पदार्थाः अति अनिवार्याः सन्ति, जीवने येषां महती उपयोगिता अस्ति, अन्येषां पदार्थानां किं करणीयं? कटिंग करणीयं। तादृश पदार्थाः निष्कासनीयाः, ते विषयाः जीवनात् बहिः करणीयाः। अतः एवं कुर्मः चेत् अस्माकं बहु या व्यस्तता अस्ति, बहूनां पदार्थानां, बहूनां विषयाणां कृते यद् धावनमस्ति तद् धावनं स्वाभाविकतया न्यूनं भवति। अतः यदा स्वाभाविकतया न्यूनं भवति तदा अस्माकं मनसः व्यग्रता न्यूना भवति, मनः शान्तं भवति। अयोग्यपदार्थाः गच्छन्ति जीवने, योग्यपदार्थाः केवलं सन्ति। अतः अस्माकं तत्र तस्य सीमा सीमिता भवति, क्राइटेरिया एका निश्चिता भवति। अतः तेन रागाः द्वेषाः ते सर्वेपि स्वाभाविकतया न्यूनाः भवन्ति। अतः साधनायाम् इदानीम् अति महत्वपूर्णं कार्यमस्ति रागद्वेष निरसनं, तेषां निष्कासनं। परन्तु एतदर्थं किमस्ति? काम्ये मतिः त्यज्यतां यदा उक्तं तदा अहं पूर्वमेव उक्तवान्, काम्यम् इत्युक्ते यस्मिन् पदार्थे किमपि विशेषं दृष्ट्वा तत् पदार्थं प्राप्तुम् इच्छामः तन्नाम काम्यम्। अर्थात् पदार्थः, विषयः। काम्ये मतिः त्यज्यताम् इत्युक्ते अत्र काम्य कर्म बुद्धिः या अस्ति, अर्थात एतत् कर्म मम कृते अत्यावश्यकमस्ति, करणीयम् इति एषा या बुद्धिः अस्ति, मतिः अस्ति, तस्य त्यागः। एतस्य अर्थः एवं नास्ति कामनानां त्यागः। कामनानां किमस्ति? वयम् इच्छामः, तस्मात् वयं न इच्छामः किमपि नास्ति। अतः कामनानां त्यागार्थं प्रयासस्य आवश्यकता नास्ति।
विषये वय अस्माकं यद् आकर्षणम् अस्ति तत् त्यजामः चेत् विषयाः स्वयमेव गच्छन्ति, इच्छा स्वयमेव न उद्भवति। इत्युक्ते विषयाणां त्यागः करणीयः, कामनाः करणीयाः इति अर्थः न। अर्थः अस्ति कामनानां त्यागाय प्रयासस्य आवश्यकता नास्ति, विषयेषु यत् बहु सौन्दर्यम् आवश्यकता एतत् सर्वं यदनुभूयते तस्य यदि त्यागं कुर्मः, आवश्यकताः यदि न्यूनं कुर्मः, तर्हि कामनाः स्वयमेव न्यूनाः भवन्ति इत्यर्थः। अतः एतस्य नामेव अस्ति वैराग्यम्। अस्माकं गुरुमाता अस्ति, अहम् इदानीं गुजरातस्य आश्रमे अस्मि, अस्माकं गुरुमाता बहु सुन्दरं बोधयति। पश्यतु, वैराग्यम् इत्युक्ते किम्? वैराग्यम् इत्युक्ते वस्तूनां त्यागः इति वैराग्यं न। अस्माकं किमपि वस्तु अस्ति, अस्माभिः न रोचते, वयं त्यजामः, तत् वैराग्यं न। अथवा कोऽपि किमपि इष्टवान्, वयं तस्मै किमपि दत्तवन्तः, तत् वैराग्यं न। वस्तूनाम् उपयोगिता नास्ति, अतः वस्तु अन्येभ्यः दीयते। यथा पुरातनानि क्रीडनकानि सन्ति, बालकः वदति इदानीं मम कृते नास्ति, भवान् स्वीकरोतु, तस्य नाम वैराग्यं नास्ति। वैराग्यं तदपि नास्ति यत् जीवने आवश्यकमस्ति, न आवश्यकं, दूरे गच्छतु, त्यजामः, तस्य नामपि वैराग्यं नास्ति। वैराग्यम् इत्युक्ते वस्तुनः योग्य अवगमन पूर्वक त्यागः, अर्थात तस्य पदार्थस्य विषये सम्यक् विचारं कुर्मः। एतस्य पदार्थस्य विषयस्य जीवने आवश्यकता का अस्ति, एतद्विना जीवितुं शक्यते अथवा न शक्यते। यदि न शक्यते तर्हि आवश्यकता अस्ति, यदि शक्यते तर्हि आवश्यकता नास्ति। कदाचित् एतस्य पदार्थस्य पारिवारिक गृह संचालनाय आवश्यकता अस्ति, करणीयम्। उदाहरणं यथा उद्योगं कुर्मः, व्यापारं कुर्मः, तदर्थं परिवारस्य गृहसदस्याः सन्ति, तेषां किञ्चित् उत्तरदायित्वम् अस्ति, तेषां पालनं करणीयमस्ति। पुत्रः अस्ति, पुत्री अस्ति, शिक्षणं दातव्यम् अस्ति, विद्यालये प्रवेशः दातव्यः अस्ति, तस्य जीवनम् उत्तमं करणीयमस्ति, तस्य जीवने उत्तमविचाराणां प्रवेशः भवतु, उत्तमविद्याः भवन्तु, तदर्थं प्रयासं कुर्मः। तेन ईश्वरस्य सेवा अस्ति। ईश्वरः अस्माकं कृते एतादृशान् बालकान् दत्त्वा अस्माकं समीपतः ईश्वरः स्वयमेव सेवां कारयति, ईश्वरस्य सेवा अस्ति। तदर्थं यदावश्यकम् अस्ति निश्चयेन करणीयं, परन्तु तदर्थं यत् नावश्यकं तदपि आनेतव्यं, तस्य अपेक्षा नास्ति। अतः यानि कर्तव्यानि सन्ति, अत्यावश्यककार्याणि सन्ति, तानि भवन्तु। श्वासं स्वीकुर्मः, शरीरम् अस्ति, भोजनम् आवश्यकं, तदर्थं कर्माणि आवश्यकानि, परन्तु तावदेव। परन्तु शरीरे येषाम् आवश्यकता नास्ति तदपि वयं स्थापयामः, नावश्यकं। शरीरसञ्चालनाय यद् आवश्यकं तद् भवतु। शरीरसञ्चालनाय जलम् आवश्यकं, जलं पर्याप्तमस्ति, परन्तु शरीरसञ्चालनाय मद्यम् आवश्यकम् इति केन उक्तं? मद्यस्य का आवश्यकता? अतः शरीर संचालनाय यदावश्यकं तदावश्यकं तद्भवतु। एवं वस्तूनां पदार्थानां विषये योग्य अवगमन पूर्वकं त्यागः, तस्य नाम अस्ति वैराग्यम् इति अस्माकं गुरुमाता अस्मान् पाठयति। अर्थात् तन्नाम वैराग्यम् अस्ति। वैराग्यम् इत्युक्ते शुष्क तद् न आवश्यकं, दूरे दूरे तिष्ठतु, दूरे, तथा नास्ति। जीवने आवश्यकता एव नास्ति, समीपे अस्ति चेदपि किमपि प्रयोजनं नास्ति। तथा मनसि भावना, सा या भावना भवति तदेव। अतः वैराग्यं विवेकतः उद्भवति। विवेकः इत्युक्ते वस्तुविचारः। एतत् योग्यम् एतद् अयोग्यं, यथा नित्यानित्य वस्तु विवेकः। अग्रे विषयः आगमिष्यति, तस्मिन् समये किञ्चित् विवेक वैराग्य विषये वयं चिन्तयामः। इदानीं तु
वैराग्यं विवेकतः संभवति। अनन्तरं विवेकः मुमुक्षूणां सम्बलमस्ति। सामान्य जनानां कृते एषः उपदेशः नास्ति। ये सामान्य जनाः सन्ति तेषां तु संसारे आसक्तिः अस्ति, तेषां कृते तु विषयः पदार्थः एतत् सर्वम् आवश्यकमस्ति, सुखम् आवश्यकमस्ति, ते तु अज्ञानिनः। परन्तु ये आत्मज्ञानम् इच्छन्ति, ये मुमुक्षवः सन्ति, तेषां कृते तद् आवश्यकमस्ति, विचारः आवश्यकः भवति। अतः तात्पर्यं किमस्ति? काम्यकर्मणां त्यागः अर्थात् कामनानां त्यागः इति तात्पर्यम्। कामनानां त्यागः यदा वदामः तदा काम्यकर्मणां त्यागः भवति। कामनाः न करणीयाः। कामनाः न करणीयाः इत्युक्ते काम्यकर्म बुद्धेः त्यागः। कामनायाः त्यागः अर्थात् तन्नाम भोगबुद्धेः, प्राप्य बुद्धेः, तद् विषया बुद्धि अस्ति तस्य त्यागः। धनमान प्रतिष्ठादिभ्यः प्राप्तुं वृत्तेः त्यागः। अस्माकं मनसि एका वृत्तिः अस्ति, धनं भवतु। अस्माकं मनसि एका वृत्तिः अस्ति, मानः, जनाः सर्वे आदरं कुर्वन्तु। अस्माकं मनसि एका बुद्धिः अस्ति, मम एका प्रतिष्ठा, अर्थात यत्र गच्छामि ते सर्वे मां सुखेन सत्कारं कुर्वन्तु अथवा कार्यक्रमेषु माम् आह्वयन्तु। इदानीं यदा वयं शिबिराणि चालयामः, वर्गं चालयामः, तादृशकार्यं कुर्मः चेत् जनानाम् अस्माकं तथा अपेक्षा भवति। अहमपि समाजे बहु एक उत्तमः कार्यकर्ता अस्मि, बहु सम्यक् कार्यं करोमि, जनाः मां जानन्तु, माम् आह्वयन्तु इत्यादि भावनाः यदा भवन्ति, अनन्तरं यदा न आह्वयति, यदा आह्वयति बहु सम्यक् अस्ति, न आह्वयति चेत् फ्यूस् भवति, पुनः वायुः निर्गतः, दुःखम् अनुभवति। अतः एतद्यदस्ति शास्त्रेषु उच्यते एषणात्रयम्, उत्प्रेषण, वित्तेषण, लोकेषण, एषणात्रयं भवति। वयम् एषणात्रयं यदस्ति तस्मिन् विषये अग्रिमसप्ताहे चिन्तयामः। यतः विषयः किञ्चित् सम्यक् अस्ति, तस्मिन् विषये इदानीं बहु वेगेन गच्छामः चेत् अहं चिन्तयामि लाभः नास्ति। अतः यदि कोऽपि किमपि प्रश्नं प्रष्टुम् इच्छति चेत् प्रष्टुं शक्नोति, परन्तु एकवारं प्रार्थनां कृत्वा समापयामः, अनन्तरं प्रश्नः भवतु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। महोदय तेष्णत्रयम् उक्तवान् किल, उत्तेष्ण वित्तेष्ण अनन्तरं तृतीयं लोकेषण। धन्यवादः। गुरुवर्य, वैराग्यस्य डेफिनेशन् इतोपि एकवारम् उच्यते चेत्। वस्तूनां योग्य अवगमन पूर्वकं त्यागः इज इक्वल टू वैराग्य। योग्य अवगमन पूर्वकम अर्थात अच्छी तरह से समझकर उसका त्याग करना, इसी को वैराग्य। योग्य योग्य अवगमन पूर्वकम